गणेशपुराणं क्रीडाखण्ड पञ्चपञ्चाशत्तमोऽध्यायः। दूतस्य प्रेषणम्। मुनिरुवाच तयोस्तु गतयो पश्चान् मोहापन्नो महान् नृपः काशीराजो हयारूढो भ्रमते स्म गृहे गृहे विनायकमचक्षणः क्व गतो भोक्त्युमित्युत विहाय मां कथं यातो मिष्टान्नं भोक्तुमेकशः गृहे गृहे पर्यपृच्छत् क्व गतोऽसौ विनायकः इदानीं बहिरायातो भुक्त्वा क्रीडितुमुत्सुकः काशीराजेन सहितो वृथा त्वं पृच्छसे कथम् एवं निराकृतः सर्वैः पुरवासी जनैरसो परमं श्रममापन्नो कुटुम्ब्य किञ्चनो यथा केचित् ऊचो शुक्लगृहे क्रीडते सो विनायकः ततो हर्षयुतः शुक्लगृहं यातो नृपस्तदा ददर्श चाङ्गणे तस्य बालं वृषगतं विभुम् दृष्ट्वा तं वृषभारूढं त्रिनेत्रमिव चापरम् प्रणम्य परया भक्त्या बद्धाञ्जलिपुटो ब्रवीत् नृपवाच न बाले साधुचरितं न ज्ञानं स्नेह एव च विहाय मां कथं भुक्तं मिष्टान्नं विविधं त्वया कवच एवमाकर्ण्य तद्वाक्यम् उवाच स विनायकः यत्र यत्र मया भुङ्क्ते तत्र भुक्तं त्वयापि च मिथ्या त्वं भाषसे मन्द बालस्वमसि बुद्धितः वदिष्यन्ति जना सर्वे पच्येति च स साक्षिकम् श्रुत्वा वैनायकं वाक्यं जना ऊचुर्नृपं तदा इदानीं हि त्वया भुक्तं विनायक समीपतः कथमित्य भाषसे त्वं वृद्धसन्नृपसत्तमा ततः प्रकृतिमापन्नो ज्ञातवान् स नृपो ब्रवीत् अज्ञेयते परामाया योगिनामपि मोहिनीं धन्योऽसि सर्वरूपेण सर्वत्र मानितो यतः कवच रोमाञ्चाञ्चितगात्रः स ध्यानमेवान्वपद्यत ततो वैनायकं रूपं स्वयमेवान्वपद्यत यथा जलं जलं क्षिप्तं जलत्वं प्रतिपद्यते पुनर्माया बलेनासो भिन्नमूर्तिर्नृपोत्तमः स तु तं शिबिकारूढं निनाय निजमन्दिरं नानावादित्रनिर्घोषैर्नृत्यैर्गीतैरनेकशः शुशुभे बालकोतीव देवेषु मदनो यथा अनुयाति सपत्नीको भक्त्या शुक्लशनैः शनैः परावर्त्य मुखं दृष्टो बालेन व्रीडत् अभृशम्
कथं प्रयातो दत्त्वास्मै वरं कंचन तोषकम् इत्येवं मनसा तस्मै ददौ सम्पत्तिमुत्तमाम् कुबेरसम्पदश्रेष्ठां सर्वाश्चर्यकरीं विभुः शुक्लपरावृत्तो दीनः सपत्नीको महामणाः कदन्न भक्षणाद्देवो रुष्ट किं त्विति चिन्तयन् नापश्यतां पर्णकुटीं चिन्तां परमिकाम्यया ततस्तु सेवका शुक्लं सुगन्धतैलमर्दनैः स्नापयित्वाप्यलञ्चक्रोर्भूषणैः काञ्चनांशुकैः तथैव तस्य पत्नीं च बलादिव नियोजिताः अत्याश्चर्ययुतौ च भौ पश्यत सर्वसम्पदः रत्नकाञ्चनभित्तिश्च मञ्चान्नानासनानि च मुक्तामणिघनैश्चित्राण्यनेकानि स्थले स्थले काञ्चनानि च भाण्डानि वस्त्राण्याच्चादनानि च भक्ष्याण्यनेकरूपाणि खाद्यानि विविधानि च दृष्ट्वेतं सकलं चोभौ परस्परमभाषत किमिदं भवनं क्षुद्रं जातमिन्द्रगृहोपमम् ततः शुक्लो ब्रवीत् पत्नीं विनायकप्रसादतः सर्वं जानीहि सुभगे न समक्षं महाविभुः ददाति तु पराक्षेसो अल्पमात्रेण तोषयन् स्वयं दत्तं बहुतरम् अल्पमेव हि मन्यते भक्त्योपपादितं स्वल्पं मन्यते बहुलं विभुः तस्मात् भयेन कामेन स्नेहेन रिपुभावतः स्मर्तव्यो नमनीयश्च स्तव्यपूज्यो हिताय च मुनिरुवाच ततस्तु नगरे गुप्तौ नरान्तकसमीरितौ आस्तां दूतौ चिरं कालं शूरश्च चपलस्तथा यच्चण्डशब्दात् त्रैलोक्यं कम्पतेष्वत्पत्रवत् यच्चिरकम्पतः कम्पं यान्ति देवा सभासवाः पराक्रमे बले शब्दे त्रैलोक्येन समस्तयोः अयं तु शिबिका मध्ये हन्तव्यो मुनिदेहजः यतोऽनेन हता दैत्या बलेन पूर्वमागताः तेषां प्रतिकृतिकार्येत् एवमुच्चो परस्परम् विद्युद्रूपं समास्थाय गर्जत स्म महारवो तत्तेजसा प्रतिहत चक्षुषा वीरसञ्चयाः किमिदम् इति चुक्रुशुर्भृशविह्वलाः एतस्मिन्नन्तरे प्राप्तौ शिबिकानिकटं तु तौ वाहापलायिथा सर्वे त्यक्त्वा तं च विनायकम् धृतो विनायकेनोभौ हस्ताभ्यां बलेनौ बलात् उत्पाटितुं धरण्यास भ्रामयामास तावुभौ करुणाद्रमणा पश्चात् स्थापयामास भूतले हन्तव्य पुरुषेणासौ
यः पराक्रमतोऽधिकः मशक्ये निहते कस्यात् पुमर्थपुरुषस्य ततः पप्रच्छ तौ कस्ये दूतौ वा कथ्यथामिति स्वशक्त्यतो कृते यत्ने न दोषपुरुषस्य एवं तद्वचनं श्रुत्वा प्रोचतु पुरतस्थिता करुणाब्धेर्भवान् क्यातो दीननाथ पितासिनः सेककृच्छोपनेता च विद्यादो भयदोपरः अन्नद पञ्चपितरो विख्याता भुवनत्रये आवां दूतौ गुप्तरूपौ नरान्तकसमीरितौ तव विघ्नकरो देव रक्षितो कृपया त्वया भूतं भव्यं भवच्चैव सर्वं जानासि सर्ववेत् एवैरेण त्वां याता हतास्ते क्षणमात्रतः एतस्मिन्नन्तरे पौरा विनायकमथ ब्रुवन् किमेतौ रक्षितौ देव दुष्टौ लोकभयङ्करो अनयोरुपकारस्तु कृतोपकृतये भवेत् पन्नगाय पयोदत्तं विषमेव हि जायते मुनिरुवाच तानुवाच ततो देवः पूर्वमेवाणयोर्मया अभयं दत्तमधुना विपरीतं कथं भवेत् इत्युक्त्वा मोचयत्तो स ततो राजा ब्रवीत् पुनः अपराधान् संख्यातान् क्षान्त्वा तौ मोचितौ रिपो मरणे जीवने जन्तोरिच्छाते कारणं मता इत्युक्त्वा मन्दिरं प्राप्तौ काशीराज विनायका नत्वा तौ सर्वलोकाश्च स्वं स्वं भवनमागमन् प्रशंसन्तो नृपं नानारूपिणं च विनायकम् प्रशंसन्तो नृपं नानारूपिणं च विनायकम् इति श्रीगणेशपुराणे क्रीडाखण्डे दूतमोचनं नाम 55तमोऽध्यायः।